తదుపరి కార్యక్రమము వేదపాఠ బ్రహ్మశ్రీ पूर्वे साक्षात् सन्ति देवाः सम्भूतः विश्वकर्मणः सर्ववर्धनादि तस्यध्वस्थाविदद्रूपमेदे तत्पुरुषस्य विश्वमायानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् एवं विद्वानं हृदय भवति कार्यपन्था विद्यते यमाय प्रजापतिच्छरति गर्भे अन्तः जायमानो बहुधा विजायते तस्य धीराः परिदानं त्रियोनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यातपदे यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये श्रुतं ब्राह्मं जनयन्तः देवा अग्रे तदप्रबन्धाने रूपम् अस्मिन् विष्णुं मनिषाणां सर्वं मनिषाणां ॐ वत्सर्गोरात्मैवहे रामं यज्ञाय रामं यज्ञपतये ॐ